ॐ वंशी विभूषितकरान्नवनीरदाभाद् पीताम्बरादरुणबिम्बफलाधरोष्ठाद् पूर्णेन्दुसुन्दरमुखाद् अरविन्दनेत्राद् कृष्णाद् वरं किमपि तत्त्वमहं न जाने। श्रीमद्भागवत महापुराणम् प्रथमस्कन्धः अथ चतुर्दशोऽध्यायः। सूत उवाच सम्प्रस्थिते द्वारकायां जिष्णो बन्धुर्दृक्षया ज्ञातुं च पुण्यश्लोकस्य कृष्णस्य च विचेष्टितम्। व्यतीतः कतिचिन्मासास्तदा नायाततोऽर्जुनः ददर्श घोररूपाणि निमित्तानि कुरुतवः। कालस्य च गतिं रौद्रां विपर्यस्तर्तु धर्मिणः पापीयस्य नृणां वार्तां क्रोधलोभान्धतादमनान् युवप्रायं व्यवहृतं साठ्यमिश्रं च सौहृदं पितृमातृसुहृदधात्री दम्पतीनां च कलगनं निमित्तान्यत्यरिष्टानि काले तनुगते नृणां लोभाद्यधर्मप्रकृतिं दृष्टोवाच अनुजं नृपः। युधिष्ठिरोवाच सम्प्रेषितो द्वारकायां विश्वरबन्धुर्दृक्षया ज्ञातुं च पुण्यश्लोकस्य कृष्णस्य च विचेष्टितम्। गतः सप्ताधुना मासा भीमसेन तवानुजः नायाति कस्य वा हेतुर्नाहं वेदेदमञ्जसा। अपि देवर्षिणादिष्टः सकालोऽयमुपस्थितः यदात्मनोऽङ्गमा क्रीडं भगवानुत्सिक्षति। यस्मान्नः सम्पदो राज्यं दारा प्राणा कुलप्रजा आसं सपत्ना विजयो लोकाश्च यदनुग्रहात् पश्चुत्पातान्नरव्याघ्रात् दिव्यान् भौमान् सदैहिकान् दारुणान् संसतो दूरात् भयं नो बुद्धिमोहनम्। ऊर्वक्षिवाहवो मह्यं स्फुरन्त्यङ्ग पुनः पुनः वेपथुश्चापि हृदये आराधास्यन्ति विप्रियं। शिवैश्वोद्यन्तमादित्यमभिरौत्य नलानना मामङ्गसारमि यूयमर्भिरे भक्तिभिरुवद सस्ताः कुर्वन्ति मां सभ्यं दक्षिणं पशवोपरे बाहांश्च पुरुषव्याघ्रलक्षैरुदतो मम। मृत्युदूतः कपोतोऽयम् उलूकः कम्पयन् मनः प्रत्युलूकश्च कुरुलादैर्निद्रौ शून्यमिच्छदः। धूम्रादिशः परिदया कम्पति भूस्सहाद्रिभिः निर्घातस्तमहास्तात् शाकं च स्तनयित्नुभिः। वायुर्वाति खरस्पर्शो रजसा विसृजंस्तमः असृग्वर्षन्ति जलदा बिभत्समिव सर्वतः। सूर्यं हतप्रभं पश्य ग्रहमर्धं मिथो दिवि ससंकुलैर्भूतगणैर्ज्वलिते इव रोदसी। नद्यो नदाश्चक्षुभिदा सरांसि च मनांसि च नज्ज्वलत्यग्निराज्येन कालोऽयं किं विदाशति। न पिबन्ति स्तनं वत्सा न दुह्यन्ति च वाचरः रुदन्त्यश्रुमुखा गावो नरिष्यन्ति शवाव्रजे। दैवतानि रुदन्ति वा स्विद्यन्ति व्युच्चलन्ति च इमे जनपदा ग्रामः पुरोद्यानकराश्रमः। भ्रष्टस्त्रियो निरानन्दा किमगं दर्शयन्ति नः मन्य एतैर्महोत्पातैर्नूनं भगवतः पदै। अनन्यपुरुषश्रेविर्हीना बुरहतसौभगा इति चिन्तयतस्तस्य दृष्टारिष्टेन चेतसा राज्ञः प्रत्यागमद्ब्रह्मन् यदुपुर्या कपिध्वजः। तं पादयोर्निपतितं यथा पूर्वमातुरम् अधोवदनमम्बिन्दुन् सृजन्तं नयनाब्जयोः विलोक्यो द्विनहृदयो पिच्छाय मञ्जं नृपः पृच्छति स्म सूर्यमध्ये संस्मरन्नारदेरितं। युधिष्ठिरोवाच कच्चिदानर्थपुर्यां नः स्वजना सुखमासते मधुभोजदसाहारः सात्वतान्दकवृष्णयः। सूरो मातामहः कच्चित् स्वस्त्यस्ते वातमारिषः मातुलः सानुजा कच्चित् कुशल्यानकदुन्दुभिः। सप्त स्वसारस्तपत्न्यो मातुलान्यसहाद्वजा आसते शस्त्रसाक्षी मम देवकी प्रमुखा स्वयं। कच्चिद्राजाहुकोचीवत् सत्पुत्रोऽस्य चानुजः हृदिकसुतो क्रूरो जयन्तर्गदशारणाः आसते कुशलं कच्चिद्दे च शत्रुजिदादयः। कच्चिदास्ते सुखं रामो भगवान् सात्वतां प्रभुः प्रद्युम्नः सर्ववृष्णीनां सुखमास्ते महारथः। गम्भीररयो निरुद्धो वर्तते भगवानुत सुषेणश्चारुदेष्णश्च साम्बोजाम्बवती सुता अन्ये च काष्ठीप्रवरः साम्बोजाम्बवती सुता।
अन्ये च काष्णे प्रवरा सपुत्रा ऋषभादयः सुषेणश्चारुदेशश्च साम्बो जाम्बवती सुता अन्ये च काष्णे प्रवरा सपुत्रा ऋषभादयः तथैवानुचरा शौरे सुतदेवोद्धवादयः सुनन्दश्रेष्ठया चान्ये सात्तर्षवाः अपि स्वस्त्या सते सर्वे रामकृष्णभुजाश्रयः अपि स्मरन्ति कुशलम् अस्माकं मद्दसौहृदाम् भगवानपि गोविन्दे ब्रह्मण्यो भक्तवत्सलः कच्चित् पुरे सुधर्मायां सुखमास्ते सुहृदवृतः मंगलाय च लोकानां क्षेमाय च भवाय च आस्ते यदुकुलाम्भोद्या वाद्योऽनन्तसखा पुमान् यद्बाहुदण्डगुप्तायां सपूर्यां यदवोर्चितः क्रीडन्ति परमानन्दं महापौरुषिका इव यत्पादशुश्रूषणमुख्यकर्मणा सत्यादयो दुष्टसहस्रयोषितः निर्जित्य सङ्कीर्तितसंस्तदाशिषो हरन्ति वज्रायुधवल्लभोचितः यद्बाहुदण्डाभ्युदयानुजीविनो यदुप्रवीराय कुतो भयामुः अधिक्रमन्त्यङ्किरिभिरारितं बलात्सवां सुधर्मां सुरसत्तमोचितम् कच्चित्तेनामयं तात भ्रष्टतेजाभिवासि मे अलब्धमानवज्ञात किं वा तात चिरोषितः कच्चिन्नाव्यतो भावै शब्दाद्वीरमङ्गलैः दत्तमुक्तमर्थिभ्य आशयाय प्रतिश्रुतम् कच्चित्त्वं ब्राह्मणं बालं गाम्भीर्यं रोगिणं स्त्रियं शरणोपसितं सत्त्वं नात्यक्षी शरणप्रदः कच्चित्त्वं नागमो गम्यं गम्यं वा सत्कृतां स्त्रियः पराजितो वात भगान्नोत्तमैर्नामशयपतिम् अपि स्विदपर्यपुङ्क्तास्त्वं सम्भोज्य वृद्धबालकां जुगुप्सितं कर्म किञ्चित् कृतवान् न यदक्षयम् केचित् पृष्ठतमे नाथहृदयेन बन्धुना शून्योष्मिरहितो नित्यं मन्यसेत्यन्यथा नरु जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे युधिष्ठिर वितर्को नाम 14 अध्यायः।